श्रीचक्रवासिनि देवी नमस्ते। श्रीवगामसुन्दरी देवी नमस्ते। श्रीकृष्णसोदरी देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। पद्मदललोचनी देवी नमस्ते। भक्तपरिपालिनी देवी नमस्ते। पर्वतवर्धिनी देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। करुणाविलासिनि देवी नमस्ते। कात्यायनि गौरी देवी नमस्ते। कदम्बवनवासिनि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। शक्तिभुवनेश्वरि देवी नमस्ते। शम्भुमनमोहिनि देवी नमस्ते। शङ्करि महेश्वरि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। अन्नपूर्णेश्वरि देवी नमस्ते। अखिलाण्डनायकि देवी नमस्ते। अभयप्रदायिनि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। सत्यस्वरूपिणि देवी नमस्ते। सद्गुरुरूपिणि देवी नमस्ते। धर्मसंवर्धिनि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। आनन्दरक्षकि देवी नमस्ते। सौभाग्यदायिनि देवी नमस्ते। सनातन फलनी देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। पाहि भुवनेश्वरि देवी नमस्ते। श्रीविद्यारूपिणि देवी नमस्ते। शक्ति श्री शारदे देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। शक्ति श्री शारदे देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते। राजराजेश्वरि देवी नमस्ते।